भवस्य नारायणचक्रवर्तीनाथस्य ललितानाथस्य पुष्यमे नक्षत्रस्य साईकरनाथस्य रोहिणी नक्षत्रस्य विजयदुर्गानाथस्य स्वाति नक्षत्रस्य नागश्रीविद्यानाथस्य विशाखा नक्षत्रस्य सायचरणनाथस्य शतभिषा नक्षत्रस्य साय व्यङ्कटसारिकानाथस्य सहकुटुम्बस्य भरद्वाजगोत्रोद्भवस्य शिवरामनाथस्य आदिलक्ष्मीनाथस्य कामेश्वरनाथस्य श्वेतनाथस्य सहकुटुम्बस्य यादवगोत्रोद्भवस्य अनिलनाथस्य अर्चनानाथस्य श्रीधरनाथस्य गौरीनाथस्य राहुलनाथस्य सहकुटुम्बस्य पस्मनलगोत्रोद्भवस्य राजरेड्डिनाथस्य सरितानाथस्य तरेनाथस्य दिव्यानाथस्य सहकुटुम्बस्य भरद्वाजगोत्रोद्भवस्य रमेशकुमारनाथस्य उषानाथस्य धीरजकुमारनाथस्य दीप्तिनाथस्य श्रवणनाथस्य लक्ष्मीश्रेष्ठानाथस्य सहकुटुम्बस्य भरद्वाजगोत्रोद्भवस्य भार्गवसगोत्रोद्भवस्य रवीन्द्रनाथस्य शैलजानाथस्य श्रीनिधिनाथस्य श्रीजानाथस्य सहकुटुम्बस्य अस्य जमानस्य गोत्रोद्भवस्य भरद्वाजगोत्रोद्भवस्य चन्द्रमौळिनाथस्य श्रीवाणीनाथस्य मल्लिकानाथस्य साई विश्वनाथनाथस्य दावल्यानाथस्य निभिरानाथस्य सायचरणीनाथस्य मोहननाथस्य सहकुटुम्बस्य गुरुपालगोत्रोद्भवस्य रामलिंगारेड्डिनाथस्य शारदारेड्डिनाथस्य दीपिकारेड्डिनाथस्य ऋतिकारेड्डिनाथस्य सहकुटुम्बस्य एरुवाकगोत्रोद्भवस्य तिरुपतिरेड्डिनाथस्य मंजुलानाथस्य श्रीनिवासरेड्डिनाथस्य श्रीशान्तरेड्डिनाथस्य सहकुटुम्बस्य बसवनगोत्रोद्भवस्य मल्लेशनाथस्य ज्योतिनाथस्य अनुषानाथस्य सहकुटुम्बस्य अस्य जमानस्य गोत्रोद्भवस्य नरसिंहमल्लिगोत्रोद्भवस्य वर्णाल श्रीनिवासराजनाथस्य सृजनानाथस्य दुर्गानाथस्य भनिष्नाथस्य मनीषनाथस्य हरदासाईनाथस्य सहकुटुम्बस्य वार्धोसगोत्रोद्भवस्य रविरामकृष्णशर्मानाथस्य रमादेवीनाथस्य साई कौशिक शर्मानाथस्य साईकेत्रनाथस्य सहकुटुम्बस्य भरद्वाजगोत्रोद्भवस्य रेणुकाभाईनाथस्य आनन्दसिंहनाथस्य निहारिकानाथस्य परमितानाथस्य वैभवनाथस्य सुरेन्द्रनाथस्य अनोदसिंहनाथस्य सहकुटुम्बस्य उदनवल्लगोत्रोद्भवस्य इंद्ररेड्डिनाथस्य श्रीशान्तिनाथस्य प्रशान्तिनाथस्य साई नरसिंहरेड्डिनाथस्य कमलकान्तरेड्डिनाथस्य सहकुटुम्बस्य अस्य जमानस्य गोत्रोद्भवस्य श्रीशट्लगोत्रोद्भवस्य रमेशनाथस्य सहकुटुम्बस्य वैरपालगोत्रोद्भवस्य सुरेश रेड्डिनाथस्य काव्यारेड्डिनाथस्य अभिररेड्डिनाथस्य सहकुटुम्बस्य अग्रपालगोत्रोद्भवस्य भानुश्रीनाथस्य जर्पलगोत्रोद्भवस्य श्रीनिवासनाथस्य अनिलनाथस्य अविनाथरेड्डिनाथस्य देवांशनाथस्य सहकुटुम्बस्य वार्पलगोत्रोद्भवस्य रविरामकृष्णशर्मानाथस्य सहकुटुम्बस्य विलशट्लगोत्रोद्भवस्य रेवन्तनाथस्य अनितानाथस्य आराध्यनाथस्य सहकुटुम्बस्य देशट्लगोत्रोद्भवस्य रामुलुनाथस्य नीलावरीनाथस्य कमलानाथस्य शंकरनाथस्य सागरनाथस्य उमा गौतमनाथस्य सहकुटुम्बस्य पराशरगोत्रोद्भवस्य मोहितनाथस्य मोहितजोशीनाथस्य कवितानाथस्य सहकुटुम्बस्य मुदिनालगोत्रोद्भवस्य विनयशेखररेड्डिनाथस्य शिरीषरेड्डिनाथस्य स्वामी अब्बाई पेरेंटन्नी अधीरांशरेड्डिनाथस्य अक्षदानाथस्य सहकुटुम्बस्य अस्य जमानस्य गोत्रोद्भवस्य टंगुडूरु गोत्रोद्भवस्य पापरेड्डिनाथस्य यादवनाथस्य वेंकटरेड्डिनाथस्य पल्लवीनाथस्य जयेन्द्ररेड्डिनाथस्य तन्शीरेड्डिनाथस्य सहकुटुम्बस्य मुक्कनेलगोत्रोद्भवस्य लक्ष्मी नरसिंहरेड्डिनाथस्य पल्लवीनाथस्य भद्रविशलरेड्डिनाथस्य साई नवग्नाथस्य रामरेड्डिनाथस्य सहकुटुम्बस्य पबगोत्रोद्भवस्य शिवतेजगौडनाथस्य लक्ष्मीप्रसन्ननाथस्य सहकुटुम्बस्य अगस्त्यमहर्षिगोत्रोद्भवस्य सत्यनारायणनाथस्य सुवर्णनाथस्य यशवन्तनाथस्य चन्द्रमनाथस्य सहकुटुम्बस्य मञ्जर्षिगोत्रोद्भवस्य प्रशान्तनाथस्य
श्रावणीनाथयस्य रेव श्रावणीनाथयस्य रेवांशार्यानाथयस्य रेवानार्यानाथयस्य सह कुटुम्बस्य पाडबाल पाडवलगोत्रोद्भवस्य वरलक्ष्मीनाथस्य भानुतेजनाथयस्य वैष्णवीनाथयस्य सह कुटुम्बस्य आत्रेयमहर्षिगोत्रोद्भवस्य रविकिरणनाथयस्य राजश्रीनाथयस्य हितांशनाथयस्य हितांशनाथयस्य यशवन्तनाथयस्य सत्यमनाथयस्य सह कुटुम्बस्य अस्यतमानस्य गोत्रोद्भवस्य कौशिकगोत्रोद्भवस्य अनुराधानाथयस्य रविकुमारनाथयस्य श्वेतानाथयस्य ऋत्विकशर्मनाथयस्य सात्विकशर्मनाथयस्य सह कुटुम्बस्य हरदसगोत्रोद्भवस्य विजयलक्ष्मीनाथयस्य प्रशान्तनाथयस्य विजयलक्ष्मीनाथयस्य श्रीकान्तनाथयस्य उषानाथयस्य शङ्करप्रणयनाथयस्य सीतारामनाथयस्य प्रज्ञानाथयस्य सह कुटुम्बस्य वेदासगोत्रोद्भवस्य सरोजनाथयस्य मैत्रेयनाथयस्य सह कुटुम्बस्य पराशरगोत्रोद्भवस्य मलिन्दजोशीनाथयस्य कवितानाथयस्य अभयनाथयस्य मोहितनाथयस्य प्रभानाथयस्य सह कुटुम्बस्य परेशलगोत्रोद्भवस्य श्रीनिवासनाथयस्य गीतानाथयस्य सन्तोषकुमारनाथयस्य मैथिलीनाथयस्य अनिलकुमारनाथयस्य सह कुटुम्बस्य विवरशलगोत्रोद्भवस्य भानुमल्ली प्रकाशनाथयस्य ललितानाथयस्य वेणुनाथयस्य वाणीनाथयस्य श्रीवर्धनाथयस्य श्रीविभानाथयस्य सह कुटुम्बस्य भरद्वासगोत्रोद्भवस्य वेङ्कटलक्ष्मण सूर्यप्रकाशनाथयस्य माधवीनाथयस्य नकुलनाथयस्य वकुलनाथयस्य सह कुटुम्बस्य पालवेल्लगोत्रोद्भवस्य वेङ्कटसाम्बशिवरानाथयस्य लक्ष्मीश्रीनाथयस्य वैष्णवीनाथयस्य सह कुटुम्बस्य आलवालगोत्रोद्भवस्य सुधाकरनाथयस्य अरविन्दनाथयस्य सह कुटुम्बस्य पुनेलगोत्रोद्भवस्य पुरुषोत्तमनाथयस्य सुकन्यानाथयस्य अश्विन्नाथयस्य दीप्तिनाथयस्य सह कुटुम्बस्य काश्यपसगोत्रोद्भवस्य उदयशङ्करनाथयस्य श्रीनिवासशर्मनाथयस्य शेषफणिनाथयस्य विजयलक्ष्मीनाथयस्य सह कुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य वेङ्कटश्रीनिवासकुमारशर्मनाथयस्य रमणीनाथयस्य सत्यवेङ्कटसुब्रह्मण्यशर्मनाथयस्य सह कुटुम्बस्य श्रीयजमानस्य सह कुटुम्बस्य अस्यतमानस्य गोत्रोद्भवस्य उदनीलगोत्रोद्भवस्य पुल्लयनाथयस्य नागलक्ष्मीनाथयस्य श्रीनुनाथयस्य एलेन्दरनाथयस्य सह कुटुम्बस्य क्षेमस्थैर्य वीर्यवचमादैश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्वेदफलपुरुषार्थसिद्ध्यर्थं श्री सदाशिवदेवताभ्यो नमः श्री चन्द्रमौलीश्वरस्वदेवताभ्यो नमः धनकनकवस्तुवाहन वंशाभिवृद्ध्यर्थोन्नत आयुरारोग्यताफलसिद्ध्यर्थोन्नत विद्याप्राप्त्यर्थोन्नत उद्योगप्राप्त्यर्थं यजमानस्य पूर्णमानव यजमानस्य व्यापारेण स्थिताधिकार्योग्यता फलसिद्ध्यर्थं यजमानस्य पुत्रेण उन्नतस्थितासिद्ध्यर्थं सहस्रीकटाक्षफलसिद्ध्यर्थं उन्नत व्यापारोद्ध्यर्थं उन्नत व्यापार उन्नत उद्योग अधिकार्योग्यताफलसिद्ध्यर्थं उन्नत उद्योगप्राप्त्यर्थं श्री सदाशिवदेवतानुग्रहप्रसादसिद्ध्यर्थं यजमानस्य सह कुटुम्बानां समस्त शत्रुबाधानिवार परिहारसिद्ध्यर्थं यजमानस्य सह कुटुम्बानां समस्तयुंसिः ओं नमः होदेरुद्राय ऐं ओं कटिस्थाने रुद्राय नमः ओं भूर्भुवस्वः नमः शम्भवे नमः शङ्कराय नमः शिवाय शोधराय च ओं ओं अर्थदामासे सुवज्योतिरौद्रेण येन वाहिमा आज्ञे विप्रहे ममावैगुंसिः ओं नमः भगवते रुद्राय ओं पूर्वस्थाने रुद्राय नमः ओं भूर्भुवस्वः नमः शम्भवे नमः शङ्कराय नमः शिवाय शोधराय च ओं नमः भगवते रुद्राय ओं ब्रह्मज्योतिरौद्रेण येन वाहिमा आज्ञे विप्रहे ममावैगुंसिः ओं नमः भगवते रुद्राय ओं जानुस्थाने रुद्राय नमः ओं भूर्भुवस्वः नमः शम्भवे नमः शङ्कराय नमः शिवाय शोधराय च ओं नमः ओं अजो अस्येकपात्रौद्रेण येन वाहिमा आज्ञे विप्रहे ममावैगुंसिः ओं नमः भगवते रुद्राय ओं जङ्घस्थाने रुद्राय नमः ओं भूर्भुवस्वः नमः शम्भवे नमः शङ्कराय नमः शिवाय शोधराय च ओं
अहिरस उद्नियोरोद्रेणानिकेन वाहिमा आग्देव्य ब्रह्मा वायुंसिः ओ नमः भवते रुद्राय वनोज्यतिषदामाच्यमुच्छन्न यज्ञकुसंविमनधातो पुनरावदस्तनताविमन्नो विश्वे देवा हिमादयन्तां गुह्याय नमः अव उपस्पृश्य अभोद्यज्ञसमेधजनानामृतधेनमि वायते मुषासं यह्वाय वक्रोया वजिहाना प्रभानवसस्रदेनागमच्छा नाभ्ये नमः अग्न्योर्धाय वकपतिः पृथिव्यायम् अपागुमृतागं सेन्मते उदयाय नमः मूर्धानं देववार्यं पृथिव्या वै ईश्वानामृताय जातवग्निं कविगुं समरामृतं जनानामासनपात्रं जनयन्त देवाः कण्ठाय नमः मर्माणि देवाभिश्चादयामि सोमस्पाराचामृतेन व्यवस्थां पुरोर्वर्योर्व्यवस्थे अस्तु जयन्तं पामणवन्दो देवाः मुखाय नमः जातवेदायिति भावकोसि वैश्वानोयति भावद्युतोसि सम्प्रजाभ्योजमानाय लोकम् ऊर्जम्बुष्टस्वा शरसे नमः ब्रह्मा आत्ममृषोत तदगामयत समात्मनामध्ययेति आत्मन्नात्मनित्यामन्त्रयत तस्मै दशमगो होतः प्रत्यश्नोत् सदशो होतः भवतो दशहोतो हवैनामिषः तं वा एतं दशहोतगुं सन्तं दशहोतेत्यदक्षते परोक्षेण परोक्षप्रियवादसङ्गते सदाशोदेवताभ्यर्मदिक्षीरेण स्नपयामि ओं नमस्ते रुद्रमन्यव उतैषवे नमः नमस्ते धन्मनेवभ्यामतये नमः याशं भवते धन्हो शिवाश रव्या यादवतार्दरुडय यादे दुष्वादनो होरवावकाशिनी तया सन्वाशिन्तमया गिरिचिन्ताभजाकृषिः यामिशङ्गिरिषन्तहस्ते वृषस्तवे शिवाङ्गिरतदाङ्कुरमाहिकं से पर्शनकतो शिवे नमसात्पागिरिषाच्छावदामसि यथा न सर्वमृजक्षमनासतो अध्यवोदभक्तापसमादेव्यभिषको अहेकु सर्वाण्यभयन् सर्वाश्रयहन्यः असोयस्ताम्रोर्णवभस्मङ्गलः ये क्षेमागुरुद्राभिदश्रितः सुरवेशकं हेरयमहे असोव्यव सप्तति नीलग्रीवा विलोहितः उदयनं गोपादषण्मुखन्तः हर्यः उदयनं विश्वाभूतानष्टामृतनः अमोऽस्तु नीलग्रीवाय सहस्राक्षाय मनुष्ये अधोयसत्त्वानहं तेभ्यः नमः प्रवञ्चनस्मभ्यः रात्रियोज्यां याश्रयः स्पैशवः परादा भगवः वत्तजनसाकं सहस्राक्षशते निशिरे हल्यानां मुखा शिवनस्वनस्मनहेदं नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय गायत्रीपुरान्तगायत्री अग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीवन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्येषान्नमदये नमो नमः वर्षेभ्यो हरकेशेभ्यः पशूनामदये नमो नमः सस्पेन्द्राय पृथिवीमदेवतीनामदये नमो नमः मब्लुषाय व्याधनेन्नामदये नमो नमः हरिकेशाय विवेदने पुष्टानामदये नमो नमः हस्ति हेत्य जगदामदये नमो नमः रुद्राय ताविने क्षेत्रानामदये नमो नमः सूतायाहन्त्यावानामदये नमो नमः रोहिताय स्तपदे वृक्षानामदये नमो नमः मन्त्रणे वाणिज्यक्षानामदये नमो नमः भवन्तये वारवसुदायषधीनामदये नमो नमः उच्चैर्घोषाय कन्दयपत्येनामदये नमो नमः कृत्स्नविदाय धावते सत्त्वनामदये नमः नमः सहमानव्याधिना व्याधिनीनामदये नमो नमः ककुभाय निषङ्गिने स्तेना नामदये नमो नमः निषङ्गिना संस्करानामदये नमो नमः वंचरे परिवंचरे स्थायुनामदये नमो नमः नमो निचेरवे परिचरायारण्यनामदये नमो नमः सृगाविभ्यो नामदये नमो नमः उष्णीशने गिरिचालकमुञ्चानामदये नमो नमः ईशमद्भ्यो धन्मभ्यश्च वो नमो नमः आदन्मानेभ्यः पर्दे दशानेभ्यश्च वो नमो नमः अयक्षद्भ्यश्च वो नमो नमः सिद्ध्य विद्येभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभावद्भ्यश्च वो नमो नमः अश्वेभ्यो अश्वभ्यश्च वो नमः नमः व्याधनेभ्यः विविध्यन्तेभ्यश्च वो नमो नमः अगुणाभ्यश्च गोनाभ्यश्च गुहदेभ्यश्च वो नमो नमः गुत्सेभ्यः गुत्सपतिभ्यश्च वो नमो नमः व्रातेभ्यः व्रातभ्यश्च वो नमो नमः गणेभ्यः गणपतिभ्यश्च वो नमो नमः विरोभ्यः ईश्वरभ्यश्च वो नमो नमः महाभ्याक्षलकेभ्यश्च वो नमो अर्थेभ्यश्च वो नमो नमः अर्थेभ्यः अर्थपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रिभ्यश्च संग्रहेतृभ्यश्च वो नमः स्तक्षभ्यश्च गारेभ्यश्च नमः कुलालेभ्यः कर्मरेभ्यश्च वो नमः पुञ्जष्टेभ्यः निषादेभ्यश्च वो नमो नमः ईशगद्भ्यश्च वो नमो नमः मृगेभ्यश्च वो नमो नमः शभ्यर्पभ्यश्च वो नमः नमः भवाय जब्दाय नमः शर्वाय प्रभुवे नमो नीलग्रीवाय गन्धाय नमः कपदिने ज्योतये नमः सहस्राक्षाय शतधन्वने नमः गिरिहाय विष्टाय नमः विष्णुमाय जयश्वाय नमः ह्रस्वाय नमः नमः वदेशवर्धयाय नमः प्रथमध्वने नमः अग्र्याय प्रथमाय नमः आशवे जाय नमः शीघ्राय शीभ्याय नमः ऊर्म्याय च वस्मन्याय नमः स्रोतस्य च द्वीप्याय च नमः ज्येष्ठाय अनुष्ठाय नमः पूर्वजाय च व्रजाय नमः मध्यमाय च वल्भाय नमः जगन्याय बुद्ध्याय नमः सौभ्याय च वृषर्याय नमः याम्याय च क्षेम्याय नमः ताराय नमः शम्भवाय च मयभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवताय च नमः तीर्त्याय च गूर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च अतनाय च नमः आचार्याय च लाद्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाक्याय च नमः हिरण्याय च पोथ्याय च नमः केकुशिलाय च अक्षयाय च नमः कपदेय च वस्ते च नमः गोष्ठ्याय च रुक्याय च नमः तल्प्याय च गेह्याय च नमः काट
मंत्रपुष्पम कड़ीना ओम राजाधिराजाय प्रसन्न साक्षिणे प्रजापते तदा ज्योतिरसोमृतं ब्रह्म Om